श्रीधन्वन्तरिस्तोत्रम्। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन् धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरा वसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगु धन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन् धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरा वसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगु धन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द। विष्णो नारायणामृत। रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन् धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं। ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं। मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात्। हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय। आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः। पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः। अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः। धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे। धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति। यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके। क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः। अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं। वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान्, अयं मे भगवत्तरः, अयं मे विश्वभेषजो, अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत, रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं, ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं, मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात्, हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय, आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगु धन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिम्। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं। दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृता युरवापचार्धा। आयुष्यवेदमनुशास्त्यवतीर्य लोके क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन् धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात् हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय सून्वन्ततात्मकृततन्वन्तरावयव तन्वन्तरार्तिजलधौ धन्वन्तरिश्च भगवान् स्वयमास देवो। नाम्ना गृणां पुरुरुजां रुज आशुहन्ति। यज्ञे च भागममृता युरवापचार्धा। आयुष्यवेदमनुषास्त्यवतीर्य लोके। क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः। अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत। रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। चन्द्रौघकान्तिममृतोरुकरैर्जगन्ति सञ्जीवयन्तममितात्मसुखं परेशं। ज्ञानं सुधाकलशमेव च सन्दधानं शीतांशुमण्डलगतं स्मरतात्मसंस्थं। मूर्ध्नि स्थितादमुत एव सुधां स्रवन्तीं भ्रूमध्यगाच्च तत एव च तानुसंस्थात्। हार्दाच्च नाभिसदनादधरस्थिताच्च ध्यात्वाभिपूरिततनुः दुरितं निहन्यात्। अज्ञानदुःखभयरोगमहाविषाणि योगोऽयमासु विनिहन्ति सुखं च दद्यात्। उन्मादविभ्रमहरः हरतश्च सान्द्र मानन्दमेव पदमापयति स्म नित्यम्। ध्यात्वैव हस्ततलगं स्वमृतं स्रवन्तम् एवं स यस्य शिरसि स्वकरं निधाय। आवर्तयेन्मनुमिमं स च वीतरोगः पापादपैति मनसा यदि भक्तिनम्रः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुडेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः। पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः। अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः। धन्वन्तरिरिति ख्यातः आयुर्वेददृगित्यभाक्। एवं धन्वन्तरिं ध्यायेत् साधकोऽभीष्टसिद्धये। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। धन्वन्तरिङ्गरुचि धन्वन्तरेरितरु धन्वन्तरी भवसुधा। धान्वन्तरावसथमन्वन्तराधिकृत धन्वन्तरौषधनिधे। धन्वन्तरङ्गशुगुधन्वन्तमायिषु वितन्वन्माब्धितनय। सून्वन्ततात्मकृततन्वन्तरावयव। तन्वन्तरार्तिजलधौ। धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना गृणां पुरुरुजां रुज आशुहन्ति। यज्ञे च भागममृता युरवापचार्धा आयुष्यवेदमनुषास्त्यवतीर्य लोके। क्षीरोदमथनोद्भूतं दिव्यगन्धानुलेपिनं सुधाकलशहस्तं तं वन्दे धन्वन्तरिं हरिं। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभिमर्शणः। अच्युतानन्तगोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे। ॐ धन धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ धं धन्वन्तरये नमः। ॐ नमो भगवते धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। इति श्रीधन्वन्तरिस्तोत्रं सम्पूर्णम्।